श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता चतुर्दशोऽध्यायः। चतुर्दशोऽध्यायः। गुणत्रयविभागयोगः। गुणत्रयविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। तमस्त्वज्ञानजं विद्धि। तमस्त्वज्ञानजं विद्धि। मोहनं सर्वदेहिनां। मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिः। प्रमादालस्य निद्राभिः। तन्निबध्नाति भारत। तन्निबध्नाति भारत। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति। सत्त्वं सुखे सञ्जयति। रजः कर्मणि भारत। रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः। ज्ञानमावृत्य तु तमः। प्रमादे सञ्जयत्युत। प्रमादे सञ्जयत्युत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। रजस्तमश्चाभिभूय। रजस्तमश्चाभिभूय। सत्त्वं भवति भारत। सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव। रजः सत्त्वं तमश्चैव। तमः सत्त्वं रजस्तथा। तमः सत्त्वं रजस्तथा। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन्। सर्वद्वारेषु देहेऽस्मिन्। प्रकाश उपजायते। प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात्। ज्ञानं यदा तदा विद्यात्। विवृद्धं सत्त्वमित्युत। विवृद्धं सत्त्वमित्युत। सर्वद्वारेषु। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः। लोभः प्रवृत्तिरारम्भः। कर्मणामशमः स्पृहा। कर्मणामशमस्पृहा। रजस्येतानि जायन्ते। रजस्येतानि जायन्ते। विवृद्धे भरतर्षभ। विवृद्धे भरतर्षभ। लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा। लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।